वासरं वाहासरस्तुः महाशिवरात्रिपर्वदिनेन प्रदोषकालसमयेन वासरं वासरस्तुः भानुवासरे शुभवासरे शुभजिदौ शुभनक्षत्रे एवं गुणविशेषणविशिष्टायां शुभनिधौ यजमानस्य श्रीमान् गोत्रोद्भवस्य नामधेयस्यायां भरद्वाजगोत्रोद्भवस्य यजमानस्य वेणुगोपालनामधेयस्यायां धर्मपत्नी समेतस्य महादेवीरथनामधेयस्यायां नागरोहिता समदाहितनामधेयस्यायां तवान्दवस्याय सह कुटुम्बानां यजमानस्य गोत्रोद्भवस्य श्रीनिवासकुमार सेवन्नामधेयस्य मम धर्मपत्नी मैथिली नाम्या अवयवजातायाः कुमार्याः हिरण्मयी नाम्या मम मातुः सुभलक्ष्मी नाम्याः सकुटुम्बस्य यजमानस्य विशेषतः कौशलगोत्रोद्भवायां पद्मनाभन्नामधेयस्यायां धर्मपत्नी समेतस्य सावित्रनामधेयायां गन्तमे भजत्तमे प्रियञ्च मे कामश्च मे कामश्च मे सौमरसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे माच्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मृतञ्च मे अमृतञ्च मे यक्षञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे अनमित्रञ्च मे अभयञ्च मे सुगञ्च मे शयनञ्च मे सुषा च मे सुदिनञ्च मे। ओम नमो भगवते रुद्राय। हरि ओम। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्याम्। अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय मानोपधिपितरं मोदकादरं प्रियामासस्तलोर्विरशीर्षः मानस्तोकेतनये मानायुषिमादोषुमादोषस्य शीर्षः वीरान्मानो रुद्रभूमिको
मोदरादरं प्रियामानस्तलोर्विनैरीशः मानस्तो एतनये मानायुष्मादोषुमादो अस्तेजीर्णः वीरान्मानो रुद्रभामितो वासरं वाहासरस्तुः महाशिवरात्रिपर्वदिनेनः प्रदोषकालसमयेन वासरं वासरस्तुः भाळवासरे शुभवासरे शुभजिदौ शुभनक्षत्रे एवं गुणविशेषणप्रतिष्ठायां शुभनिधौ यजमानसश्रीवदा श्रीमान् गोत्रोद्भवस्य नामधेयस्यायाम् भरद्वाजगोत्रोद्भवस्य यजमानस्य वेणुगोपालनामधेयस्यायां धर्मपत्नीसमेतस्य महादवीरतनामधेयस्यायाम् नागरोहिता समसाहितनामधेयस्यायां सवान्दवस्याय सह कुटुम्बानां यजमानस्य गोत्रोद्भवस्य श्रीनिवासकुमार सेवन्नामधेयस्य मम धर्मपत्नी मैथिली नाम्या अवयवजातायाः कुमार्याः हिरण्मयी नाम्या मम मातुः सुभलक्ष्मी नाम्याः सकुटुम्बस्य यजमानस्य विशेषतः कौशलगोत्रोद्भवायां पद्मनाभन्नामधेयस्यायां धर्मपत्नीसमेतस्य सावित्रनामधेयायां Shivaya. Om Namah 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 Shivaya. वासरं वाहासरस्तुः महाशिवरात्रिपर्वदिनेनः प्रदोषकालसमयेन वासरं वासरस्तुः भाळवासरे शुभवासरे शुभजिदौ शुभनक्षत्रे एवं गुणविशेषणप्रतिष्ठायां शुभनिधौ यजमानसश्रीवदा श्रीमान् गोत्रोद्भवस्य नामधेयस्यायाम् भरद्वाजगोत्रोद्भवस्य यजमानस्य वेणुगोपालनामधेयस्यायां धर्मपत्नीसमेतस्य महादवीरतनामधेयस्यायाम् नागरोहिता समसाहितनामधेयस्यायां सवान्दवस्याय सह कुटुम्बानां यजमानस्य गोत्रोद्भवस्य श्रीनिवासकुमार सेवन्नामधेयस्य मम धर्मपत्नी मैथिली नाम्या अवयवजातायाः कुमार्याः हिरण्मयी नाम्या मम मातुः सुभलक्ष्मी नाम्याः सकुटुम्बस्य यजमानस्य विशेषतः कौशलगोत्रोद्भवायां पद्मनाभन्नामधेयस्यायां धर्मपत्नीसमेतस्य सावित्रनामधेयायां कल्पयन् मुखं किमस्य कौमाहो काऊरुवारावचे रावणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरुतदस्य वैश्य पद्मागं सूर्यो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुरारिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोऽप्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोदरात् तथा लोकागम् अकल्पयत् Shivaya, Om Namah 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 Shivaya, Om Nam
वासरं वाहासरस्तुः महाशिवरात्रिपर्वदिनेन प्रदोषकालसमयेन वासरं वासरस्तुः भानुवासरे शुभवासरे शुभजिदौ शुभनक्षत्रे एवं गुणविशेषणप्रतिष्ठायां शुभविधौ यजमानस्य श्रीमान् गोत्रोद्भवस्य नामधेयस्यायाम् भरद्वाजगोत्रोद्भवस्य यजमानस्य वेणुगोपालनामधेयस्यायां धर्मपत्नी समेतस्य महादवीरतनामधेयस्यायां नागरोहिता समसाहितनामधेयस्यायां सदान्दवस्याय सह कुटुम्बानां यजमानस्य गोत्रोद्भवस्य श्रीनिवासकुमार सर्वनामधेयस्य मम धर्मपत्नी मैथिली नाम्या अवयवजातायाः कुमार्याः हिरण्मयी नाम्या मम मातुः सुभलक्ष्मी नाम्याः सककुटुम्बस्य यजमानस्य विशेषतः कौशलगोत्रोद्भवायां पद्मनाभनामधेयस्यायां धर्मपत्नी समेतस्य सावित्रनामधेयायां कल्पयन् मुखं किमस्य कौमाहो कापुरुवादावचे रावणोऽस्य मुखमासीत् बाहुराजन्यकृतः पूर्वतदस्य वैश्य पद्मागं सूर्यो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुरादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यासीत् अन्तरिक्षं शीर्ष्णोऽद्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोदरात् तथा लोकागम् अकल्पयत् प्रजानां भवति माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीशानां सूर्याभाः सोमनन्दनस्य सोमिनो मह्यं ददान सोमिने न क्रोधो न मात्सर्यं न लोभो न शुभामते भवन्ति कृतपुण्यानां भक्तानां श्रीसोऽहं जपे सदा वर्षन्तु देवो वर्ष विष्णुना रोहन्तु सर्वबीजानवब्रह्मविशोदहे पद्मप्रिये प्रिये विष्णुमनोरूपे तत्पादपद्ममयि सन्निधस्व यासा पद्मासनस्सामुदगदितने पद्मभद्रायताक्षी गम्भीरावर्तना विस्तनवरणशुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गजैर्मणिगणगदशतैः हेमकुम्भैः नित्यं सा मां सहस्रवसतु गृहे सर्वमाङ्गल्ययुक्ताः लक्ष्मी श्रीर्लक्ष्मी वरलक्ष्मी च प्रसन्ना मम सर्वं बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽम्बां जगदीश्वरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते ओम जातवेदसे सुनवास्यानवेदाति यतो निदहाति वेदः सरः परिषदति दुर्गाणि विश्वा नावेव सिंहं तुलितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलैः सुजुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वङ्गारयानभ्यो अस्मान् स्वस्य विरति दुर्गाणि विश्वा ओजपृथ्वे बहुनादौ मे भवानो भवाय दुर्याय शक्याय संयोः अतः आमन्यसूक्तः रास्ते मन्यो आमन्यसद्रसाय सहगोदरस्यते विश्वमांशको राज्येन ददानायं प्रजायिनाथस्तुतेन सहसासम्पदा मन्यो इन्द्रो मन्यो एवादेवो मन्योर्होतावनो जातवेदः मन्यो विदहीनते मनो
यः आमाहिनो मन्यो तपसा सुनोतः मन्यो तपसन्तवीन्द्रमहेतुः यत्रोऽमित्रः आरुद्रः अन्योः आयुष्मन्योः भरस्वन्नः गाम्भीर्यम् చేతిలో కానీ अगोर्भ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः देव पार्वतीपते हर हर महादेव शंभो शंकर शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय అమ్మ అందరూ హారం తీసుకోండి తీసుకున్నాను नमस्करोमि नमः पार्वतीपतये हर हर महादेव शंभो शंकर हर देवलो शंकर भगवान की श्री कैलासाधिपति महाराज की नमः पार्वती शंभो अन्तर्बहिश्चरत् सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगमसमुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशिकं हृदयं चाप्यथोमुखम् अधो निश्चामिदस्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भावे विश्वस्यायतनं महत् स
सन्ततगं शिलाभिस्थुलं मत्याकोशसन्निभं तस्याङ्गे सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाचिर्विश्वतो वः सोऽग्रभिर्विभजन्तिष्ठन्नाहारमजकविः एयगोद्धुमदस्यायस्पयस्तस्य सन्नदा सन्तापयति स्कन्देन पादोदस्यः